वेद्य मम नाम प्रांजल अस्ति मम नाम दिव्यांशल अस्ति आवाम युष्माकं समक्षे रामः भरतः संवादं करिष्यावः अभिवादी रूप राता एही इच्छा कुमार स्वास्ति आयुष्मान भवः अनुग्रहतोऽस्मि भ्राता किमत्रम् अत्र आगतः गमनात् पूर्व अस्माकं पित्रः एकः पुत्र वने वसित् अपरः राजा भवेत् इति आज्ञापितवान् अहं चतुर्दश वर्षाणि वने निवसित् किन्तु त्वम् अयोध्यां प्रति गच्छसि न तत् पितुः आज्ञा नास्ति पिता मा वनम् आज्ञापयत् त्वं राजा भवसि अहं राज्यं स्वीकुर्वन् न शक्नोमि शोभनम् अहं स्वीकुर्वन् अस्मि यत् त्वं राजा न भविष्यसि अहं राज्यं गृह्णामि किन्तु पितुः वचनं मिथ्या न करिष्यावः तदनन्तरं चतुर्दश वर्षाणि मम स्थाने राज्यं प्रशासयसि परन्तु भ्राता अहं निर्दोषः बालकः एतादृशं महत् राज्यं कथं प्रबन्धयिष्यामि एतस्य कार्यस्य सम्पादने सर्वे मन्त्रिणा साहाय्यं करिष्यन्ति उचितं भ्राता यदि अहं भवद्भ्यो किमपि याचयामि तर्हि त्वं तानि मम कृते दास्यसि आं त्वं मम किमपि पृच्छसि पादाभ्यां पादुकं देहि मे मम पादुकं किं करिष्यसि भ्राता तव राज्यं तव कृते सह भवतः उत्तराधिकारीरूपेण भविष्यति यदा भवतः तत्र न अस्ति तदा सिंहासने कः उपविशति अहं तव पादुकां सिंहासने भवतः राजचन्द्ररूपेण स्थापयिष्यामि आशीर्वादं गृहीत्वा एव राज्यकार्यं करिष्यामि Now, tag number 32B.